इत्थं तुल्ययोगितालङ्कारस्य लक्षणं पर्यवसन्नं भवति यत् प्रकृतानाम एव अप्रकृतानाम एव वा गुणक्रियादि रूपैक धर्मान्वयः तुल्ययोगिता वर्तते। तुल्ययोगितायां केवलानां प्रस्तुतानामेव भवति एक धर्माभिः संबंधः, अथवा केवलानां अप्रस्तुतानामेव एक धर्माभिः संबंधः भवति। तदेव उक्तं नियतानां सकृद्धर्मः सा पुनस्तुल्ययोगिता। तत्र प्रकृतानामेव एक धर्मान्वय रूपः यह वर्तते तुल्ययोगितालंकारः। तस्य उदाहरणं दत्तं वर्तते। पाण्डुक्षामं वदनं हृदयं सरसं तवालसं च वपुः आवेदयति नितान्तं क्षेत्रीय रोगं सखी हृदन्तः। अत्र काचन सखी प्रिय विरहेण दूयमानां नायिकां कथयति विरहेण विरहज्वरेण त्वं भृशं पीडिता वर्तसे धैर्यम् अवलम्बनीयम् यतः त्वदीय शरीरस्य दशा दयनीया वर्तते। सा कथयति हे सखी नितान्तम् अतिशयेन आवेदयति ज्ञापयति बोधयति। किं बोधयति? आवेदन क्रियायाः कर्तृपदार्थः कः वर्तते? तत्र कर्तृपदार्थः उच्यते वदनम् आवेदयति। तव मुखम् आवेदयति ज्ञापयति अतिशयेन सूचयति। किं सूचयति? किंच कीदृशं तव वदनं मुखं तब पांडु वर्तते शुभ्रवर्णं वर्तते। तब पांडु वर्णं पुनः कीदृशं तच्छामं क्षीणं मुखं वदनं।
क्षय धातोः त प्रत्ययः वर्तते, क्षायो मः इति त प्रत्ययस्य तकारस्य म आदेशः भवति क्षामः। क्षामम् अस्य अर्थः वर्तते क्षीणं पाण्डुवर्णं च तव वदनम् आवेदयति, सूचयति। किं सूचयति? तर्हि उच्यते क्षेत्रीय रोगम। क्षेत्रीय रोगम सूचयति। अत्र क्षेत्रीय रोगेण असाध्यः रोगः बोध्यते, यह राजयक्ष्मा इति उच्यते। तर्हि राजयक्ष्मरूपं रोगं सूचयति। अत्र क्षेत्रीय शब्दः यः वर्तते, अत्र क्षेत्र शब्दः शरीरस्य बोधकः अस्ति। क्षेत्र शब्दस्य शरीरबोधकत्वं श्रीमद्भगवद्गीतायाम् उक्तम्। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। अत्र क्षेत्र शब्दः शरीरबोधकः। तत्र क्षेत्रीयच इति आदेशः निपातितः भवति। पाणिनीयं सूत्रं वर्तते क्षेत्रीयच परक्षेत्रे चिकित्स्यः। यह रोगः असाध्यः भवति अस्मिन् क्षेत्रे, अस्मिन् शरीरे चिकित्सितुं न शक्यते, अपितु परक्षेत्रे अर्थात जन्मांतरे यस्य चिकित्सा संभवति सो साध्यः रोगः क्षेत्रीयः उच्यते। देहांतरे चिकित्सायाः अस्मिन् देहे यः असाध्यः एतद्देह पर्यन्तं यह रोगः सिद्ध्यति, यह रोगः तिष्ठति, स क्षेत्रीय रोगः। तो क्षेत्रीय इति पदम् अत्र राजयक्ष्म रूपं तात्कालिकम् असाध्यं रोगं बोधयति। तत्तव पाण्डुवर्णं क्षीणं च मुखं राजयक्ष्म रोगं दुस्साध्यं रोगं नितान्तम् आवेदयति। पुनः तव हृदयं यत् वर्तते तत् हृदयं यपि तमेव क्षेत्रीय रोगं आवेदयति, राजयक्ष्म रोगं सूचयति।
कीदृशं हृदयं तर्हि वर्तते सरसं रसेन सहितं सरसं हृदयमपि क्षेत्रीयरोगं सूचयति। एवं अलसं यत् वर्तते वपुः तव आलस्ययुक्तं यत् शरीरं वर्तते तत् शरीरमपि क्षेत्रीयरोगं सूचयति। भावः वर्तते यदा राजयक्ष्मरोगः भवति, राजयक्ष्मा भवति तदा मुखं पाण्डु भवति, मुखं क्षीणं भवति, हृदये कफस्य वृद्धि भवति, अतः कफेन हृदयं सरसं भवति, शरीरे निरन्तरं आलस्यं भवति, एवं वपुः अलसयुक्तं वर्तते। तो मन्ये हे सखी तव हृदन्तः, तव हृदः अन्तः मध्ये विद्यमानं क्षेत्रीयरोगम् आवेदयति। तव पाण्डुना क्षीणेन मुखेन कफयुक्तेन हृदयेन अलसेन वपुषा च सूच्यते यत् तव हृदन्तः क्षेत्रीयरोगः वर्तते। अयम् अर्थः वर्तते। पुनः यत्र व्यङ्ग्यार्थः अपि भवति, यदा विरहः भवति तो विरह कालेपि विरह संतापेन मुखं क्षीणं भवति, पाण्डुवर्णं भवति, हृदयं रसेन युक्तं अनुरागेन युक्तं भवति। यं नायिका अभिलषति तं प्रति अनुरागः हृदन्तः तिष्ठति। वपुषि आलस्यं च तत्रापि भवति, विरह कालेपि भवति। एवं एष रोगः मन्ये क्षेत्रीयः वर्तते। अत्र क्षेत्रीयः रोगः कश्चन नायक विशेषः तव क्षेत्रे वर्तते, तत्संबंधी अयम रोगः वर्तते, अर्थात विरहजन्यः अयम वर्तते तव रोगः विद्यते इति अर्थः भवति। एवं अत्र श्रृंगारः अपि प्रतीयते। क्षेत्रीयरोगस्य राजयक्ष्मरोगस्य दुस्साध्यत्वेन भावी मरणस्य सूचनात् अत्र शोकः करुणः अपि व्यज्यते इति अन्या वार्ता भवति। अत्र तु कथम तुल्ययोगितालंकारः संगच्छते
इति विभावनीयं वर्तते। अत्र विरहिणी नायिका प्रस्तुता अस्ति, प्रकृता वर्तते। तस्याः मुखादयः अपि, तस्याः वदनं मुखं हृदयं वपुश्च प्रकृतम् एव वर्तते। यतोहि नायिका संबंधिषु एतेषु वदन हृदय वपुषु श्रोत्री वक्त्री बुद्धिस्थत्वं वर्तते। नायिका अपि स्वकीयानि मुखादीनि जानाति, एवं च वक्त्री सखी अपि जानाति। तर्हि वक्त्री श्रोत्री बुद्धि विषयत्व रूपं प्रकरणम् अत्र त्रिषु अपि पदार्थेषु अस्ति। अत्र त्रयः ये पदार्थाः ते प्रकृताः एव भवन्ति, प्रस्तुताः एव भवन्ति। तेषां सर्वेषां त्रयाणां पदार्थानां आवेदयति इति पदेन बोध्यः क्षेत्रीय रोग कर्मक ज्ञापन रूपः, क्रियारूपः, ज्ञापन क्रियारूपः धर्मः वर्तते। तर्हि क्षेत्रीय रोगम आवेदयति इति क्रियारूपः धर्मः सकृते अस्ति। तो नियतानां इह प्रकृतानां एव वदन हृदय वपुषां क्षेत्रीय रोग कर्मक ज्ञापन क्रियारूपेण एकेनैव धर्मेण, आवेदन क्रियारूपेण एकेनैव धर्मेण संबंधः वर्तते। अतः अत्र तुल्य योगिता अलंकारः अत्र अस्ति। तुल्यः चासौ योगः, तुल्य योगः, तुल्यः अन्वयः, एक धर्मान्वयः अत्र अस्ति। तुल्यः वर्तते गुणक्रियादि धर्म संबंधः ययोः या येषां ते तुल्ययोगिनः। तुल्ययोग शब्दात् अत्र इनि प्रत्ययः कृतः। तर्हि तुल्ययोगिनः इति पदेन अत्र प्रस्तुताः एव पदार्थाः ग्राह्याः अथवा अप्रस्तुताः एव पदार्थाः ग्राह्याः। तत्तुल्ययोगिनः यथा अत्र वदन हृदय वपु रूपाः पदार्थाः सन्ति,
यतो हि येषाम् आवेदन क्रियया तुल्यः योगः वर्तते समानः योगः अस्ति तर्हि तुल्यश्चासौ योगः तुल्ययोगः तुल्ययोगः यत्र नित्यत्वेन भवति ते तुल्ययोगिनः तुल्ययोगिनां भावः तुल्ययोगिता इति तुल्ययोगिता पदस्य निर्वचनं विग्रहो वा व्याख्याकारैः विहितः। ईनि प्रत्ययः अत्र यः वर्तते स नित्यरूपे अर्थे अथवा अतिशय रूपे अर्थे स्वीकर्तुं शक्यते। तेन तुल्यः योगः येषां ते तुल्ययोगाः इति बहुब्रीहिणा एव मतुबर्थस्य प्रतीतेः सिद्धौ तत्र न कर्मधारयान् मत्वर्थीयः बहुब्रीहिश्चेत् तदर्थ प्रतिपत्तिकरः इति नियमेन मतुबर्थस्य इन प्रत्ययस्य अप्राप्तिः भवति इति शंका न कर्तव्या। यतो हि बहुब्रीहिणा केवल तुल्य संबंधवत्वम् एव प्रतीयते। इनि प्रत्ययेनैव अत्र तुल्य संबंधे नित्यत्वं सातिशयत्वं च प्रतीयते। एवं यह प्रकृतानां वदन हृदय वपुषाम् आवेदन रूपया एकया एव क्रियया संबंधः अतः तुल्य योगिता अस्ति। यदि येषु त्रिषु पदार्थेषु कश्चन एकः अपि पदार्थः अप्रकृतः भवेत् अन्यः प्रकृतः भवेत् तदा तु दीपकम् एव स्यात्। दीपकलक्षणस्य प्रवृत्तेः अतः नियतानाम् इति पदेन एवकारः यत्र विवक्षितः वर्तते अतएव वृत्तौ लिखितं वर्तते नियतानां प्राकरणिकानाम् एव अप्राकरणिकानाम् एव वा एकधर्माभिसंबन्धः तुल्ययोगिता अस्ति। एवं प्रकृतानाम् एकधर्माभिसंबन्धः यत्र वर्तते तदुदाहरणम् अत्र दत्तं। पुनः अपरम उदाहरणं दीयते यत्र अप्रकृतानामेव उपमानभूतानामेव पदार्थानाम् एकधर्माभिसंबन्धः विद्यते। तत्पद्यं वर्तते कुमुदकमल नील नीरजालिः ललित विलास जुषोः दृशोः पुरः का अमृतमृत रश्मि रंबुजन्म प्रतिहतमेक पदे तवाननस्य। अत्र कश्चन चाटुकारः नायकः
प्रेयस्याः नायिकायाः नयनयोः वर्णनं करोति। स वदति तव दृशोः तव नयनयोः पुरः अग्रे का भवति, अर्थात किमपि न भवति। तव नयनयोः समक्षं व्यर्था निःसौन्दर्या निष्प्रयोजना च भवति। सा का वर्तते कुमुदकमलनीलनीरजालिः। अत्र कुमुदानि कमलानि नीलनीरजानि च इति द्वन्द्वसमासः पूर्वं विधेयः। नीलनीरजानि इत्यत्र तु कर्मधारयः पूर्वं कर्तव्यः। नीलानि च इमानि नीरजानि। एवं कुमुदकमल नील नीरजानि तेषां कुमुदकमल नील नीरजानां या वर्तते आलिः पंक्तिः वर्तते। सा पंक्तिः तव दृशोः पुरः का भवति, अर्थात व्यर्था वर्तते। तव दृशोः नयनयोः उपमा न कुमुदेन न कमलेन न नीलनीरजेन दातुं शक्यते। एकं कुमुदम् एकं कमलम् एकं नीलकमलं नीलनीरजं तु दूरे तिष्ठतु, तेषां समूहः अपि तव दृशोः सौन्दर्यस्य समक्षं निःसौन्दर्यः वर्तते। तयोः समूहः तो कुमुदानाम् आली तव दृशोः पुरः का वर्तते, कमलानाम् आलिः तव पुरः का वर्तते, नीलनीरजानाम् आलिः तव पुरः का वर्तते। कुमुदेभ्यः अपि सौन्दर्यं, कमलेभ्यः अपि सौन्दर्यं, नीलनीरजेभ्यः अपि सौन्दर्यम् अधिकं वर्तते। कस्मात् तो ललित विलास जुषोः कीदृशोः दृशोः तो तव दृशोः तव नयनयोः ललिताः चेतोहराः मनोहराः विलासाः सन्ति। किन्तु एते मनोहराः विलासाः न कुमुदेषु न कमलेषु न नील नीरजेषु सन्ति। अतः ललित विलास जुटत्वात् ललितान् विलासान् या जुषते सेवते सा ललित विलास जुट जुषी प्रीति सेवनयोः इति धातुः वर्तते। तो ललिताः विलासाः तव दृग्भ्यां प्रीतिं कुर्वन्ति, तव दृशौ सेवन्ते। सेवकः स्वामिनं न मुञ्चति,
यतो हि यदि मुञ्चति तर्हि तत्र सेवकत्वम् एव न भवति। तो ललित विलास जुषोः ललितैः विलासैः सेवितयोः तव नयनयोः पुरः कुमुदकमल नील नीलजालिः का वर्तते अर्थात सा किमपि नास्ति। पुनः किं वर्तते? ऐसा तु तव दृशोः दशा कि तव दृशो समक्षम एतेषां कुमुदादीनां वैयर्थ्यं प्रतिपहाति, किंतु तव यत् मुखं वर्तते तव आननस्य पुरः, तव मुखस्य पुरः एकपदे एकस्मिन्नेव समये प्रतिहतं मारितं निर्जितम् इति भावः। तव मुखस्य पुरः एकस्मिन्नेव काले युगपदेव प्रतिभतं भवति, निर्जितं भवति, पराजितं भवति। किं किं त उच्यते अमृतम्। अमृतादपि माधुर्यातिशयः तव आनने वर्तते, अतः पूर्वं माधुर्यातिशयेन सगर्वं यत् अमृतं तत् यदि तव मुखस्य समीपम् आयाति तदा स तत् अमृतं गर्वहीनं भवति, पराजितं भवति। तव मुखे सौंदर्य माधुर्यातिशयं विलोक्य एवं अमृत रश्मि यह वर्तते चंद्रः अमृताः अमृततुल्याः वा रश्मयः किरणाः यस्य, तो स चंद्रः अपि प्रतिहतः भवति, निर्जितः भवति। चंद्रे पूर्वं गर्वः आसीत्, अहमेव सर्वेषु पदार्थेषु आह्लादकतमः, आह्लादकत्वं मयि सर्वतोधिकं वर्तते। किंतु यदा तव मुखस्य समीपम् अमृतरश्मि आयाति तर्हि सोऽपि प्रतिहतः भवति, आहतः हतप्रभा भवति। तव मुखे स्वनिष्ठाह्लादकत्वापेक्षया अधिकस्य आह्लादकस्य दर्शनात् एवं अम्बुजन्म अम्बुनः जन्म यस्य तत् अम्बुजन्म अर्थात कमलम, जलात् यस्य जन्म भवति। जन्माद्युत्तर पदः बहुव्रीहि व्यधिकरण बहुव्रीहि अपि भवति इति वामनेन काव्यालंकार सूत्रे प्रतिपादितं वर्तते। तो अम्बुनः जलात् जन्मस्य जन्म यस्य तत् अम्बुजन्म, अम्बुजन्म कमलं यपि एकस्मिन्नेव पदे प्रतिहतं भवति। कमले गर्वः आसीत्, मयि
रक्तिमिणः अतिशयः वर्तते, मयि सौरभस्य अतिशयः वर्तते, मदपेक्षया नान्यत् किमपि रक्तं रक्तवर्णं नान्यत् किमपि अधिकं सौरभवत् वर्तते। अतः कमलम् अपि यदा तवाननस्य पुरः आगच्छति तदा कमलम् अपि प्रतिहतं भवति। प्रतिहतम् इति एकशेषेण नपुंसकलिङ्गस्य एकवचनं कृतं। तत्र अमृतम् इति नपुंसकलिङ्गम्, अम्बुजन्म इत्यपि नपुंसकलिङ्गम्, किन्तु मध्ये अमृतरश्मिः इति पुल्लिङ्गः शब्दः आगतः। अतः नपुंसकम् अनपुंसके नैकवच्चास्यान्यतरस्याम् इति सूत्रेण यत्र एकशेषः जातः, अनपुंसकेन अमृतरश्मि शब्देन संबंधात् प्रतिहतः यः वर्तते अनपुंसक शब्दः, तेन सह उक्तः प्रतिहतम् इति नपुंसक शब्दः, तत्र नपुंसकम् एव शेषः भवति। प्रतिहतानि इति भाव्यं, किन्तु विकल्पात् अत्र प्रतिहतम् इति एकवचनं प्रत्तम वर्तते। अत्र नायिकायाः दृशौ वर्णनीयौ स्तः, दृशौ वर्णनीये स्तः, नयने वर्णनीये स्तः। अतः नयन पदार्थः अत्र वर्तते उपमेयभूतः। तस्य उपमानभूताः पदार्थाः सन्ति कुमुदादयः। अतः उपमानत्वेन कुमुदकमल नीलनीरजरूपाः पदार्थाः अप्रकृताः सन्ति। एषाम् अप्रकृतानां पदार्थानां का वर्तते इति किम शब्देन कैमर्थ्यात् व्यर्थता बोधिता, पराजयः एव बोधितः। अतः का इति पदेन बोध्यं यत् वर्तते वैयर्थ्यम्, वैयर्थ्यरूपः यः धर्मः, निष्प्रयोजनत्वरूपः यः वर्तते धर्मः, स धर्मः अप्रकृते कुमुदे कमले नीलनीरजे च अन्वेति। एवं कुमुद कमल नीलनीरजानां नायिका दृगुपमान भूतानां केति पदेन बोध्येन वैयर्थ्यरूपेण धर्मेण सह संबंधः वर्तते एकेन धर्मेण। अतः अत्र अप्रकृतानामेव सकृत् धर्मः। पुनः अस्य पद्यस्य उत्तरार्धे प्रतिहतम् इति पदेन प्रतिघात रूपः निर्जय रूपः यः क्रियालक्षणः धर्मः अस्ति, तस्य धर्मस्य संबंधः अमृतेन अमृतरश्मिना अम्बुजन्मना च वर्तते। अर्थात
आननम् उपमेयं वर्तते। आननस्य उपमेयरूपेण अत्र त्रयः पदार्थाः सन्ति। अमृतं, चन्द्रः, कमलं च। अतः एते अप्रकृताः पदार्थाः। एषाम् अप्रकृतानां पदार्थानां निर्जितत्वरूपेण प्रतिहतत्वरूपेण एकेन धर्मेण सह सम्बन्धः वर्णितः अस्ति। अतः अत्रापि अप्रकृत पदार्थ निष्ठा तुल्य योगिता वर्तते। इत्थं यत्र केवलानां प्रकृतानामेव केवलानाम् अप्रकृतानामेव एक धर्माभिः सम्बन्धः तुल्य योगिता वर्तते। दीपके तु उभयोः सम्बन्धः एक धर्माभिः सम्बन्धः भवति, प्रकृतस्य अप्रकृतस्य च। इत्येष भेदः वर्तते। इत्थं तुल्ययोगितालङ्कारः अत्र विचारितः भवति। अत्र विशेषरूपेण टीकायाम् उक्तं वर्तते यत् कुवलयानन्दे तुल्ययोगितायाः अपरः अपि भेदः स्वीकृतः अस्ति। तस्य भेदस्यापि अंतर्भावः अत्रैव द्वयोः एव भेदयोः वर्तते। तृतीयः भेदः तत्र न संभवति। तत्र उदाहरणं दत्तं वर्तते। अस्ति प्रदीयते पराभूतिः मित्रसात्रवयोः त्वया। कस्यचित् राज्ञः वर्णनं वर्तते कि हे राजन् त्वया पराभूतिः दीयते। कयोः? तो मित्रसात्रवयोः। युगपत्वं मित्रे शत्रौ च पराभूतिं प्रददासि। अत्र अर्थभेदः भवति। राज्ञा मित्रे पराभूतिः दीयते। परा उत्कृष्टा या वर्तते, भूतिः ऐश्वर्यं तत् दीयते। राजा मित्रं ऐश्वर्यवत् करोति। यः शत्रुः वर्तते तत्रापि पराभूतिः दीयते, अर्थात् पराभूतिः पराभवः प्रदीयते, पराभवः दीयते। एवं अत्र पराभूति शब्दः श्लिष्टः, अर्थः यद्यपि भिन्नः, तर्हि एकधर्माभिः सम्बन्धः कथम् अत्र भविष्यति? मित्रे तो पराभूतिः परमैश्वर्यं दीयते, एवं च शत्रौ च तु पराभवः दीयते। तो एक धर्माभिः सम्बन्धः यत्र वास्तवः नास्ति, श्लेषवशात् भवति। अतः भिन्नायपि
तुल्ययोगिता भवति इति वर्तते कुवलयानंदे। हिताहिते वृत्तितौल्यम अपरा तुल्ययोगिता। हिते मने मित्रे, यहिते अहिते च यत्र वृत्तेः व्यापारस्य तुल्यता वर्ण्यते तौल्यं वर्ण्यते तत्र अपरा तुल्ययोगिता भवति। तत्र टीकाकाराः वदन्ति अपरा का भविष्यति यद्यपि यत्र भिन्नौ धर्मौ किन्तु साहित्यशास्त्रे एकेन शब्देन बोधितयोः धर्मयोः भिन्नयोः अपि अभेदः स्वीक्रियते। तो श्लेषभित्तिका भेदाध्यवसायेन द्वयोः धर्मयोः यत्र पिण्डीकृतत्वेन अभेदः एव सम्मतः, अतः अत्रापि पृथक् अत्रापि सा एव तुल्ययोगिता वर्तते। श्लेषवशात् भिन्नयोः अपि धर्मयोः एकत्वात्, अतः एक धर्माभिसंबंधः यत्रापि वर्तते। एवं अन्ये विचाराः सन्ति ते अप्रकृताः सन्ति, अतः ते त्यज्यन्ते। एवं प्रकृतानामेव पदार्थानाम् अप्रकृतानामेव वा पदार्थानाम् एक धर्माभिसंबंधः तुल्ययोगिता। तत्र तुल्ययोगिता भवतु अथवा दीपकं भवतु, उभयत्र साम्यं यत् भवति उपमाया भवति सा व्यंग्या भवति। यथा अत्रैव नयनयोः कुमुदादिभिः सह उपमा व्यज्यते, एवं आननस्य अमृतादिभिः सह उपमा व्यज्यते। एवमेव पूर्वस्मिन् उदाहरणे वदन हृदय वपुषामपि परस्परं सादृश्यं क्षेत्रीय रोग कर्मक ज्ञापन कर्तृत्व रूपम धर्मम आदाय सादृश्यम वर्तते। क्षेत्रीय रोग कर्मकम आवेदनम यत् अस्ति तत्कर्तृत्वम त्रिषु अपि वर्तते। तेन वदनम इव हृदयम, हृदयम इव वदनम, एवं हृदयम इव वपुः, वपुः इव हृदयम, वपुः इव वदनम इति साम्ये सादृश्ये पर्यवसानं भवति। यतः त्रिषु एतेषु प्रस्तुतेषु पदार्थेषु क्षेत्रीय रोग कर्मकम आवेदनम समानं वर्तते, तत्कर्तृत्वं वा समानं वर्तते। तो विवक्षितेन तादृशावेदन रूपेण धर्मेण सादृश्यं व्यंग्यं भवति। तो दीपके तुल्ययोगितायां च यद्यपि उपमा व्यज्यते, तत्र उपमा गुणीभूता भवति, वाच्यः अलङ्कारः एव प्रधानं भवति, अतः यत्र गुणीभूत व्यंग्यं भवति इति ध्वनिकारस्य मतं वर्तते। किन्तु व्यक्ति विवेककारस्य मते यत्र उपमायाः एव प्राधान्यं वर्तते इति तु अन्या वार्ता। अस्तु, अद्य एतावदेव उक्त्वा विरम्यते।